नाभ्या आसीदन्तरिक्षगो शीर्ष्णोद्यौः समवर्धत। पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकां चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्राणि धायेत्। गायत्रीमन्त्रेण पात्राणि प्रोक्षयेत्। सत्यन्त्वरदेन परिहिञ्जामि। धेनुमुद्रयाम् अमृतीकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वक नमस्कारं करोमि।